मया समर्पिताः इमां सौवर्णीं दक्षिणां यत्किञ्चिदपि स्वीकृत्य अत्रोपमिष्टानां ते तेषां भगवद्भागवताचार्याणां सन्निधौ विज्ञापनं मया क्रियते क्रियमाणं विज्ञापनम् अवधानेन श्रूयताम् अस्य श्री भगवतो देवदेवोत्तमस्याः अपारकारुण्य सौशील्य वात्सल्य औदार्य ऐश्वर्य सौन्दर्य महोदयेः जगत्कुटुम्बिनः जगत् संरक्षणार्थमवतीर्णस्याः श्री सीता लक्ष्मण हनुमत् समेत श्री रामचंद्र स्वामिनः कृपया लोक कल्याणार्थं राजराष्ट्राभिवृद्ध्यर्थं आलयाभिवृद्ध्यर्थं सर्वेषां प्राणिनां प्रजानां आयुः आरोग्यदा सिद्ध्यर्थं हनुमत् दीक्षापीठ व्यवस्थापकानां श्री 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 दुर्गा प्रसाद स्वामिना आध्यक्षे अनुष्ठीयमाना अष्टोत्तर शतकलशाभिषेकाख्य कर्मणि तन्मध्ये दत्तक्रियाकलापाः निर्विघ्नाः निर्वस्तिन्नाश्च भूयासुररि भवन्तो महान्तो न गृह्णन्तु तदास्तु मम च योग्यता सिद्धिरस्तिरि अनुगृह्णन्तु भवन्तः यदा सिद्धिरस्तु तैरनुगृहीतः स्वासने उपविश्य ओम नमः अग्नेवर्चो विहवेश्वस्तवजं वेन्दाना स्तनुवं भुषेम मह्यन्नमन्दां प्रतिशस्तदस्रस्मयात्यक्षेण पृतनादेव मम देवा विहवे सन्तु सर्वनिन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वादः पवतां कामे अस्मिन् मयि देवाद्रविणमाजनं धामय्यासीरस्तु मयि देवहूतिः दैव्याहोतारावनिषन्धपूर्वेरिष्टास्याम तनुवासु वीराः मह्यं यदन्तु मम यानि हत्यागूतिः सत्यामनसो मे अस्तु येनो मानिकाः गतमच्चनाहं विश्वे देवासा अभिमोचना मे देवी सदुर्वीरुरुणकृणोदमिश्वे देवासा इह वीरलब्धो मास्महि प्रजया मातनोभिर्मारधामद्विधरे सोमराजन् अग्निर्मन्यं प्रतिनुदन् पुरस्तादलब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्जायन्तु निगुतः पुनस्ते महिषान् चित्तं प्रबोध विनेशते धाताधातॄणां भुवनस्य जस्पतिर्देवगुं सवितारमभिमादि शाहौः इमं यज्ञमस्विना वा बृहस्पतिर्देवाः पाहान्ते यजमानं यद्धादे पुरुह्यजानो महिषस्तर्मजगुं सदस्मिन् हवे पुरुहूतः पुरुक्षु समप्रयानै हर्यस्तमृडयेन्द्रमानो रीरिषो मापवादाः येन सपत्नापदे भवन् विन्द्राग्निभ्यामपबाधा महेतान् वसवो रुद्रादित्या उपरिस्पृशं मोग्रं जयत्तार मधिराजमक्रन्ने